पुष्परङ्गोली आर्ट् श्रीवेङ्कटेश्वरस्तोत्रम् कमलाकुचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते स चतुर्मुखषण्मुख पञ्चमुखे प्रमुखा किल दैवतमौलिमने शरणागतवत्सलसारनिधे परिपालय मामृषशैलपतेवेलतया तव भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे अधिवेङ्कटशैलमुदारमतेर्जनताभिमताधिकदानरतात् परदेवतया गदितानि गमयि कमलादयितान्न दयितान्न परङ्कलये कलवेणुरवावसगोपवधू शतकोटिवृतात् स्मरकोटिसमात् प्रतिपल्लविकाभिमतात् सुकदात् वसुदेव सुतान्नपरं कलये अभिराम गुणाकरदा जगदेक जगदे कनुर्धरधीरमते रघुनायक राम रमेश विभो वरदो भवदेव दयाजलधे अवनीतनया कमनीयकरं रजनीकरचारुमुखाम्बुरुहम् रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये सुमुखं सुहृदं सुलभं सुकधं स्वनुजं च सुखाय अपहाय रघुद्वयमन्यमहं न कथञ्चन कञ्चन जातु भजे विना वेङ्कटेशं ननाथो ननाद सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ अहं दुरदस्ते पदम्भोजयुग्म प्रणामेच्छयागत्य सेवां करोमि सकृत्सेवया नित्यसेवा फलं त्वम् प्रयच्छ प्रयच्छ प्रभो वेङ्कटेशा अज्ञानिना दया दोषान् शेषान् विहितान् हरे क्षमस्वस्थम क्षमस्वस्थम शेषाम थैंक्स फॉर वॉचिंग इफ यू लाइक दिस वीडियो प्लीज डू लाइक शेयर एंड सब्सक्राइब